एतम्। नमो नमः वार्तावली दर्शकाः। वार्तावल्याः त्रिज्या प्रभागान्तरवर्तिनी संवादक्रमे एतस्मिन् अङ्के अस्माभिः सह संवादार्थम् उपस्थितः अस्ति कश्चन विशिष्टः संस्कृतशिक्षकः, यः सहस्रशः छात्रान् अथ च सामाजिकान् संस्कृतसम्भाषणं पाठितवान्। संस्कृतशिक्षकः सन् कुशलसङ्घटकः असौ अस्ति श्रीमान् कौशलकिशोर तिवारीवर्यः। महोदय, एतस्मिन् संवादक्रमे भवते हार्दिकं स्वागतं व्याहरामि। नमो नमः। नमो नमः। महोदय, सर्वप्रथमं वयं ज्ञातुमिच्छामः भवतः जीवनयात्रायाः विषये। भवान् कदा कुत्र संस्कृतम् अधीतवान्? वस्तुतः मम जीवनयात्रा काचित् विशिष्टा यात्रा नास्ति। यथा सामान्याः छात्राः संस्कृतक्षेत्रं प्रति आगच्छन्ति तथैव अहमपि आगतः। मम जन्म बिहारप्रदेशस्य पूर्वीचम्पारण्यम् इति जनपदस्य एकस्मिन् लघुग्रामे जातः। मम पिता कृषकः अस्ति, अत्यन्तं संस्कारी वैष्णवपरिवारः। मम मातृपक्षीयाः संस्कृतक्षेत्रे आसन्, नाम मातुलादयः। तत्र विशेष्य कामेश्वर सिंह दरभंगा संस्कृतविश्वविद्यालये ज्योतिष्प्राध्यापकरूपेण मम मातुलः डॉक्टर दिनेश ओझा, तस्य प्रेरणया एव अहं संस्कृतक्षेत्रम् आगतः। मम विद्यालयशिक्षा तत्रैव बिहारे एव जाता। अनन्तरं काशीम् आगत्य सर्वविद्याध्ययनादिकं कृतं। तत्रैव प्रायशः 2000तमे वर्षे संस्कृतभारत्या सह मम परिचयः जातः। तदा अहं शास्त्रीकक्षायां पठन् आसम्। तत्रैव संस्कृतकार्यं कुर्वन् अग्रे अग्रे यथा यथा संघटनेन उत्तरदायित्वं दत्तं, कार्यं कृतं। भाषा विशेषज्ञत्वेन भवान् विविधासु संस्थासु गच्छति। तत्र NCERT भवतु SCERT वा, तत्र भवदीयः वस्तुतः कः अस्ति अनुभवः? वस्तुतः न केवलं तादृश शैक्षणिकसंस्थानेषु अपि तु समाजे अपि इदानीं पश्यामः तर्हि न केवलं संस्कृतभाषादृष्ट्या अपि तु भारतदृष्ट्या, भारतीयतादृष्ट्या, भारतीयगौरवदृष्ट्या समग्र समाजे एकम् उत्तमं सुन्दरं वातावरणं दृश्यते। तथैव शैक्षणिकसमाजे अपि विशेषेण तादृशसंस्थानेषु तत्रत्य जनाः पुनश्च तत्र ये विद्वांसः गच्छन्ति तेषु परस्परम् इदानीं कथं नूतनतया भारतदृष्ट्या, भारतीय ज्ञानपरंपरा दृष्ट्या कर्तुं शक्यते इति वारं वारं जिज्ञासा, तेषां प्रयत्नः इदानीं प्रचलति। वस्तुतः भारताय, भारतीय ज्ञानपरंपरायाः कृते अयम् अवसरः अत्यन्तं सुखदः अस्ति इति अहं भावयामि। तेषु संस्कृतशिक्षणसंस्थानेषु अथवा शिक्षासंस्थानेषु वस्तुतः संस्कृतस्य कीदृशीं स्थितिं भवान् पश्यति अधुना? वस्तुतः अहं पूर्वमपि गच्छामि स्म एतादृश शैक्षिकसंस्थासु। तत्र संस्कृतज्ञानां स्थितिः इत्युक्ते संस्कृतविभागेषु तेषाम् आह्वानं, तत्रैव तेषां कार्यम्। इदानीं विज्ञान, सामाजिकविज्ञान, अर्थशास्त्र, पॉलिटिकल साइंस इत्यादि सर्वविभागेषु संस्कृतज्ञानां गमनागमनं, पुनश्च संस्कृतज्ञानां तत्र कार्यं। किमर्थम् इत्युक्ते राष्ट्रीयशिक्षानीतौ एतदुक्तमस्ति यद् भारतीयज्ञानपरम्पराम् आश्रित्य सर्वविधसाहित्यानां रचना भवतु। तर्हि भारतीयज्ञानपरम्परा कुतः आगच्छति? भारतीयज्ञानपरम्परा तु वेद, उपनिषद, पुराण, स्मृतिग्रन्थाः तेभ्यः एव सर्वं प्राप्यते। अतः तन्निमित्तं संस्कृतज्ञाः सर्वत्र अपेक्षन्ते। एतस्मिन्नेव क्रमे तावत् ज्ञातुमिच्छामि यत् राष्ट्रीयशिक्षानीतौ संस्कृतस्य अथ च भारतीयभाषाणां विशिष्य संरक्षणं कथं क्रियमाणमस्ति, पुनश्च एतावता यत् कृतं तत्तु सम्यक् एव, तस्य परिणामः अपि अधुना दृश्यमानः अस्ति। भविष्ये वस्तुतः किं किम् अस्माभिः साधनीयं? कुत्रापि परिवर्तनम् आनेतुं, विशेषेण शिक्षणक्षेत्रे तत्र नीतिः, शिक्षकाः, पाठ्यक्रमः, समाजः, अभिभावकः, छात्रः एवं बहुविध आयामाः भवन्ति। अतः सर्व आयामेषु
इदानीं जागरूकतायाः आवश्यकता अस्ति। संस्कृतक्षेत्रे अथवा संस्कृतशास्त्रस्य या महिमा अस्ति, यद् तस्य अभिज्ञानमस्ति, तद् वस्तुतः बोधयितुम् अस्माकं संस्कृत कार्यकर्तॄणाम् उपरि अथवा संस्कृतविदुषाम् उपरि महत् उत्तरदायित्वम् आगतमस्ति। वस्तुतः राष्ट्रीयशिक्षानीतिदृष्ट्या इदानीं यानि साहित्यानि रच्यमानानि सन्ति, विशेषेण संस्कृतसाहित्यानि, तानि यदि वयं पश्यामः, तानि सर्वाणि अपि साहित्यानि सम्प्रेषणमाध्यमेन अर्थात् संवादमाध्यमेन कथं छात्राः पाठनीयाः, कथं संस्कृतमाध्यमेन संस्कृतं पाठनीयम् इति अत्यन्तं वैज्ञानिकतया सर्वमपि बोधितमस्ति। गतवर्षे केवलं षष्ठकक्षायाः पुस्तकानि आगतानि आसन्। एतस्मिन् वर्षे नवमकक्षापर्यन्तं पुस्तकानि आगच्छन्ति। संस्कृतसाहित्यम् आगतं, किन्तु तेषां पाठनं कथं करणीयं सरलमानकसंस्कृतमाध्यमेन, तया दृष्ट्या अस्माकं संस्कृतभारती कार्यकर्तॄणाम् उपरि महत् उत्तरदायित्वम् आगतमस्ति। वस्तुतः संस्कृतमाध्यमेन कथं पाठनीयं, संस्कृतभारती पद्धति स्वयं सिद्धपद्धतिः अस्ति। तद्वारा लक्षशः छात्राः, न केवलं छात्राः अपि तु सामाजिकाः संस्कृतं पठित्वा धाराप्रवाहरूपेण संस्कृतं वदन्तः सन्ति, संस्कृतशास्त्रं च पठन्तः सन्ति। अतः वयं समग्रदेशे अनन्तरं निश्चयेन एतादृश प्रशिक्षणं शिक्षकेभ्यः दद्मश्चेत् उत्तमं भवेत्। जानीमः वयं यद् भवान् प्रायः 25 वर्षेभ्यः संस्कृतभारत्याः कार्यकर्ता अस्ति, विभिन्नानि दायित्वानि भवान् निरूढवान्। वस्तुतः सङ्घटनबलेन संस्कृतकार्यस्य कीदृशं स्वरूपं भवान् पूर्वं दृष्टवान्, कथं च अधुना पश्यति? बहु उत्तमं पृष्टं। यदा 25 वर्षेभ्यः प्राक् अहं संस्कृतभारत्या सह युक्तः अभवम्, तदा अहं सामान्यतः शास्त्रिकक्षायां पठन् आसम्। किन्तु काशीसदृश शास्त्रनगरी अस्ति सा काशी। तादृशनगर्यां समाजे किं संस्कृतजगति अपि संस्कृतभारत्याः तावती स्वीकार्यता न आसीत्। यतोहि संस्कृतभारती सङ्घटनस्य यद् उदात्तलक्ष्यमस्ति, आरम्भे सम्भाषणं, सम्भाषणात् शास्त्रं प्रति गमनं, पुनश्च शास्त्रद्वारा भारतस्य परमवैभवप्राप्तिः, न केवलं भारतस्य परमवैभवप्राप्तिः अपितु सम्पूर्णमानवस्य, मानवसमूहस्य अथवा सम्पूर्णसृष्टेः कल्याणं। यथा संस्कृतस्य लक्ष्यं तथैव संस्कृतभारत्याः अपि लक्ष्यं। तदारभ्य वयं शनैः शनैः सर्वमपि अपमानादिकं सोढ्वा कार्यं कुर्वन्तः। इदानीं यदा विद्वद्भिः अवलोकितं संस्कृतभारत्याः लक्ष्यं, तदा इदानीं ते विद्वांसः सहैव संस्कृतसमाजः संस्कृतभारतीं प्रति अत्यन्तं सकारात्मकं भावं दर्शयति। वस्तुतः इदानीं संस्कृतभारती स्वरूपं पश्यामः। भारतस्य सर्वराज्येषु प्रायशः सर्वजनपदेषु 80% विकासखण्डेषु संस्कृतभारती कार्यमस्ति। अहं तु एवं चिन्तयामि, संस्कृतभारती किमपि विशिष्टं सङ्घटनं नास्ति। वस्तुतः संस्कृतप्रेमिणां, संस्कृतानुरागिणां, सर्वसंस्कृतसंस्थानां सम्भूय कार्यकरणस्य एकं केन्द्रमस्ति। तस्य केन्द्रम् इदानीं देहल्यां सौभाग्येन प्रणवः इति नाम्ना अत्र अन्ताराष्ट्रीयकार्यालयस्य अत्र उद्घाटनं जायमानमस्ति। वस्तुतः तत् केन्द्रम् अद्भुतं केन्द्रं भविष्यति, यत्र अहर्निशं वयं संस्कृतपठनपाठनं, संस्कृतकार्यं कर्तुं शक्नुमः। एवं अन्ते तावत् ये अस्माकं दर्शकाः, ये संस्कृतप्रेमिणः सन्ति, सम्भवतः संस्कृतभारत्याः कारणेन संस्कृतेन भाषमाणाः अपि स्युः, तादृशेभ्यः दर्शकेभ्यः भवदीयः कः स्यात् सन्देशः? संस्कृतं प्रति यावत् शक्यं सकारात्मकं वातावरणं निर्मातव्यं। संस्कृतस्य वस्तुतः इदानीम् उदयकालः अस्ति। संस्कृतं पठितुं सामान्यः समाजः इच्छति। अस्माभिः संस्कृतकार्यकर्तृभिः
तादृशपन्थाह्वानं स्वीकर्तुं सिद्धैर्भाव्यम्। अस्तु महोदय, एतस्मै संस्कृतमयसंवादार्थं भवान् अस्मभ्यं समयं कल्पितवान्। तदर्थं दूरदर्शनसमाचारपक्षतः वार्तावलीगणपक्षतः च भवते हार्दिकान् धन्यवादान् व्याहरामि। नमो नमः। वस्तुतः मादृशाय अत्यन्तं सामान्यसंस्कृतशिक्षकाय भवन्तः अपि अवसरं दत्तवन्तः, तदर्थं भवद्भ्यः सर्वेभ्यः अपि धन्यवादं विरमामि। नमो नमः। महाशय धर्मपाल जी के 103